कृष्ण गोविंद हरे मुरारे, हे नाथ नारायण वासुदेव। अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति। ओम नमो भगवते वासुदेवाय। अथ द्वादशोऽध्यायः। श्रुतोवाच नमो धर्माय महते नमः कृष्णाय वेदसे। ब्राह्मणेभ्यः नमस्कृत्य धर्मान् भक्षे सनातनान्। एतद्वः कथितं विप्रा विष्णोः सरितमद्भुतं। भवद्भिर्यदहं पृष्ठो नराणां पुरुषोचितम्। अत्र संकीर्तितः साक्षात् सर्वपापहरो हरि नारायणो ऋषिकेशो भगवान् सात्वतां पति। अत्र ब्रह्मपरं गुह्यं जगतः प्रोवाप्यं ज्ञानं तदुपाख्यानं प्रोक्तं विज्ञानसंयुतं। भक्तियोगसमाख्यातो वैराग्यं च तदाश्रयं पारीक्षितमुपाख्यानं नारदाख्यानमेव च। प्रायो भवेशो राजर्षिर्विप्रशापात् परीक्षितः सुखस्य ब्रह्मर्षभस्य संवादस्य परीक्षितः। योगधारणयोत्क्रान्ति संवादो नारदादयोः अवतारानुगीतं च सर्गः प्राधानिको कृतः। विदुरोद्धव संवाद क्षत्रिय मैत्रेयो सत पुराण संहिता प्रश्नो महापुरुष संस्थितिः। ततः प्राकृतिक सर्ग सप्त वैकृतिकास्तये ततो ब्रह्मांड संभूतिर्वैराज पुरुषो यत। कालस्य भूत सूक्ष्मस्य गति पद्म समद्भव भवोद्धरणीं बोधिर्हिरण्याक्षवधो यथा। ऊर्ध्वतिर्यग वाक्सर्गो रुद्र सर्ग सदैव च अर्धनारीनरस्याद यतः स्वयंभुवो मनुः। शतरूपादया स्त्रीणामाद्या प्रकृतिरुत्तमा सन्तानो धर्मपत्नीनां कर्दमस्य प्रजापतेः। अवतारो भगवतः कपिलस्य महात्मनः देवहूत्यास्य संवाद कपिलेन च धीमता नवब्रह्मसमुत्पत्तिर्दक्षयज्ञविनाशनं ध्रुवस्य चरितं पश्चात् वृद्धोः प्राचीनवरैषः। नारदस्य संवादस्ततः प्रयप्रथं द्विजाः नाभेस्ततोऽनुचरितं वृषभस्य भरतस्य च। द्वीपवर्षसमुद्राणां गिरिनद्योपवर्णनं ज्योतिषचक्रस्य संस्थानं पाताल नरकस्थितिः। दक्षजनप्रचेतोभ्यः सत्पुत्रीणां च सन्ततिः यतो देवासुरनरास्त्रयज्ञखगादयः। त्वाष्टशतमिथुनं पुत्रयो सतिर्द्विजाः दैत्यसुरचरितं प्रह्लादस्य महात्मनः। मन्वन्तरान्वतारस्य विष्णोदय शिरादय कौर्मं धान्वन्तरं मात्स्यं दामनं च जगत्पतेः। क्षीरोदमहनं तद्वदमृताब्धे दिभोगसां देवासुरमहायुद्धे राजवंशानुकीर्तनम्। इक्ष्वाकुजन्मतद्वंशः महात्मनः तारोपाख्यानमेव च सूर्यवंशानुकरणं सुषादाद्यान्ध्रिकादयः। सौकन्यं जातसर्याते ककुत्स्थस्य धीमतः खट्वाङ्गस्य च मान्धातु सौभर्यसगरस्य च रामस्य कौसलेन्द्रस्य चरितं किल्बिषापहं निवेदनपरित्याग जनकानं सुसम्भव। रामस्य भार्गवेन्द्रस्य निक्षत्रकर्णं भवहैलस्य सोमवंशस्य यातिर्नहुषस्य च। दौस्यन्तिर्भरतस्यापि शन्तनुस्तत्सुतस्य च यातिर्ज्येष्ठपुत्रस्य यदूर्वं सोऽनुकृत यत्रावतीर्णो भगवान् कृष्णाख्यो जगदीश्वरः वसुदेवप्रियचन्द्रनः प्रीतिसगोकुले। तस्य कर्माण्यपाराणि कीर्तितान्यसुरन्ति स पूतना सुभयावानं सकटोच्चाटनं सोऽनावर्तस्य निःशेषः। तथैव भगवत्सयोधेनुगस्य स प्राचुर्ब्रह्मस्य संक्षयः। गोपानां च परित्राणां दावाग्नेः परिसर्वतः दमनं कालीयस्याहिर्महाहिर्नन्दमोक्षं भक्तर्याप्तान्यानं यत्र दृष्टो चिदप्रदैः। प्रसादो एकपत्नीभ्यः विप्राणां सानुधापनं गोवर्धनोद्धारणं च शक्रस्य दुरवेरतयज्ञाभिषेकं कृष्णस्य स्त्रीभिः क्रीडाचराति च। शङ्खचूडसुदुर्भिर्वधोरिष्टस्य केचिनाटूरागमनं प्रसानं रामकृष्णयोः प्रशस्त्रीणां विलापस्य मधुरालोकं तथागतमुष्टिकसाणूरकंसादीनां संयोगतः। मृतस्यानयनं शूलो पुनः शान्तिवनिर्गृहो मधुरायां निवसता एव चक्रस्य प्रियं कुमुद्धवरामाभ्यां युधेन हरिणां द्विजा। जरासन्दसमानीत सैन्यस्य बहुशोभदाघातं यवनेन्द्रस्य कुशलतया निवेशनम् आदानं पारिजातस्य सुधर्मायासुरालयात् रुक्मिण्यहरणं युद्धे ब्रह्मत्य द्विशतो हरे। हरस्य द्रवणं युद्धे बाणस्य वज्रकर्तनं प्राग्दिशोऽति हत्वा कन्यानं हरणं दैत्यपौण्ड्रकसाल्वानं दन्तवक्त्रं दुर्मदेः सम्परो द्विविधा पीठो मूढः बन्धनादयः।
महात्म्य जबदस्तेषां वारुण्यस्य सदाहनं धारावतरणं भूमिर्निभीक्षीकृत्य पाण्डवान् विप्राः शापपदेशेन संहारः सुविरचित उत्तमसंवादो वासुदेवस्य साधुता यत्रापि विद्यायगिला प्रोक्ता धर्मविनिर्णय ततोपर्णपरित्याग आत्मयोगानुभावता युगलक्षणवृत्तिः कलौनिनामुपप्लवसुदरविधत्सप्रलयोत्पत्तित्रिविधा तथा देहत्यागसराजर्षरिविष्णुरातस्य धीमतः साका प्रणयनमृजर्मार्कण्डेयस्य महापुरुषविन्यासः सूर्यस्य जगदात्मना इति सूक्तं द्विश्रेष्ठः यत्पृष्ठोऽहमिह शिवादिनावतारकर्माणि कीर्तनानि सर्वशः पतितः स्खलितः सार्थः क्षुत्वा वा विवशो ब्रुवन् हरये रमेत्युच्चरपुच्छते सर्वार्थगात् संकीर्त्यमानो भगवानन्तः श्रुतानुभावो व्यसनं हि पुंसां प्रविश्य चित्तं विधुनोत्यशेषं यथा तमूर्खो भ्रमिपाति वातः मृषा गिरस्ता यशतीरसत्कथा न कथ्यते यद् भगवान् अधोक्षज तदेव सत्यं तदुहैव मङ्गलं तदेव पुण्यं भगवद् गुणोदयं तदेव रम्यं रुचिरं नभं नभं तदेव शश्वन् मनसोन्महोत्सवम् तदेव स्वकारणवशोषणं नृणां यदुत्तमश्लोकेशो न गीयते न तदेव तस्यत्रपदं हरेर्यशो जगत्पवित्रं प्रगृणीतगर्हिः तद्भाङ्गतीर्थं न दुहं सुसेवितं यत्राच्युतस्तत्र हि साधको मलाः सर्वाविसर्गो जनतागसंप्लवो यस्मिन् प्रतिश्लोकमबद्धवद्यपि नामान्यनन्तस्य यशोऽङ्कितानि यत् शृण्वन्ति गायन्ति गृह्णन्ति साधवः नैष्कर्म्यमप्यच्युतभाववर्जितं न शोभते ज्ञानमलं निरञ्जनं कुतः पुनः सत्सदवद्रमीश्वरेण जयप्रीतं कर्म यदप्यनुत्तमम्